ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्दो स्तूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र एकविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् एकविंशे पाठे तावत् वयम् आदौ पठितवन्तः तत्र तर्ज भर्त्स तर्जने तर्जनार्थे एतद् धातुद्वयं पठितं। तदनन्तरं बस्त गन्ध अर्दने, ततः विष्कहिंसायाम् अत्र हिष्क इत्येवमपि केचन पठन्ति, ततः निष्कपरिमाणे, ततः लल ईप्सायां कूणसङ्कोचे तूणपूरणे भ्रूण आशा विशङ्कयोः, आशार्थे विशङ्कार्थे च, ततः षठश्लाघायां यक्षपूजायां स्यमवितर्के गूर उद्यमने शमलक्ष आलोचने कुत्स अवक्षेपणे इति एतान् धातून् वयं पठितवन्तः। गतपाठे व्याख्यायाः इमाः पङ्क्तयः प्रवृत्ताः। गूर उद्यमने अयं दीर्घोपधः गूरयते, तुदादौ तु गुरी उद्यमने इति ह्रस्वोपधः, दिवादौ तु धूरी गूरी हिंसागत्योः इति दीर्घोपधः एव इति केचित्, ह्रस्वोपधः इत्यन्ये इति एतावत्पर्यन्तः तत्र भागः व्याख्यायाः अस्माभिः पठितः। अयम् एकविंशः पाठः अस्मत्क्रमे गतपाठः अभूत्। अधुना तावत् चुरादिप्रकरणस्यास्य द्वाविंशः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र अग्रे वयं धातुं पश्यामश्चेत् त्रुटच्छेदने, छेदनार्थकः भवति अग्रिमः धातुः। अत्र लघुपदगुणः भवति, अतः त्रोटि इति ण्यन्तः धातुः सम्पन्नः भवति। अस्य लटि त्रोटयते, त्रोटयेते, त्रोटयन्ते, त्रोटयसे, त्रोटयेथे, त्रोटयन्ते, त्रोटये, त्रोटयावहे, त्रोटयामहे। लिटि त्रोटयाञ्चक्रे, त्रोटयाञ्चक्राते, त्रोटयाञ्चक्रिरे, त्रोटयाञ्चकृषे, त्रोटयाञ्चक्राथे, त्रोटयाञ्चकृड्वे, त्रोटयाञ्चक्रे, त्रोटयाञ्चकृवहे, त्रोटयाञ्चकृमहे। भुवः अनुप्रयोगे त्रोटयाम्बभूव, त्रोटयाम्बभूवतुः, त्रोटयाम्बभूवुः, त्रोटयाम्बभूविथ, त्रोटयाम्बभूवथुः, त्रोटयाम्बभूव, त्रोटयाम्बभूव, त्रोटयाम्बभूविव, त्रोटयाम्बभूविम। असः अनुप्रयोगे त्रोटयामास, त्रोटयामासतुः, त्रोटयामासुः, त्रोटयामासिथ, त्रोटयामासथुः, त्रोटयामास, त्रोटयामास, त्रोटयामासिव, त्रोटयामासिम। लुटि त्रोटयिता, त्रोटयितारौ, त्रोटयितारः, त्रोटयितासि, त्रोटयितासे, त्रोटयितासाथे, त्रोटयिताध्वे, त्रोटयिताहे, त्रोटयितास्वहे, त्रोटयितास्महे। लृटि त्रोटयिष्यते, त्रोटयिष्येते, त्रोटयिष्यन्ते, त्रोटयिष्यसे, त्रोटयिष्येथे, त्रोटयिष्यध्वे, त्रोटयिष्ये, त्रोटयिष्यावहे, त्रोटयिष्यामहे। लोटि त्रोटयतात्, त्रोटयतां, त्रोटयेतां, त्रोटयन्तां, त्रोटयस्व, त्रोटयेथां, त्रोटयध्वं, त्रोटयै, त्रोटयावहै, त्रोटयामहै। ततः लोटि अनैव लङि अत्रोटयत, अत्रोटयेताम्, अत्रोटयन्त, अत्रोटयथाः, अत्रोटयेथाम्, अत्रोटयध्वम्, अत्रोटये, अत्रोटयावहि, अत्रोटयामहि।
विधिलिङ्गि त्रोटयेत त्रोटयेयातां त्रोटयेरन् त्रोटयेथाः त्रोटयेयाथां त्रोटयेध्वं त्रोटयेय त्रोटयेवहि त्रोटयेमहि आशीर्लिङ्गि त्रोटयीषीष्ट त्रोटयीषियास्तां त्रोटयीषीरन् त्रोटयीषीष्ठाः त्रोटयीषियास्थां त्रोटयीषीढ्वं त्रोटयीषीय त्रोटयीषीवहि त्रोटयीषीमहि लुङि अतुत्रुटत अतुत्रुटेताम् अतुत्रुटन्त अतुत्रुटथाः अतुत्रुटेथाम् अतुत्रुटध्वम् अतुत्रुटे अतुत्रुटावहि अतुत्रुटामहि लृङ्लकारे अत्रोटयिष्यत अत्रोटयिष्येताम् अत्रोटयिष्यन्त अत्रोटयिष्यथाः अत्रोटयिष्येथाम् अत्रोटयिष्यध्वम् अत्रोटयिष्ये अत्रोटयिष्यावहि अत्रोटयिष्यामहि मूले उच्यते कुट इत्येके नाम केचन एतं धातुं कुट इति रूपेण पठन्ति। अत्रापि लघुपदगुणे सति कोटि इति धातुः जायते ण्यन्तः, अतः लटि कोटयते कोटयेते कोटयन्ते कोटयसे कोटयेथे कोटयध्वे कोटये कोटयावहे कोटयामहे लिटि कोटयाञ्चक्रे कोटयाञ्चक्राते कोटयाञ्चक्रिरे कोटयाञ्चकृषे कोटयाञ्चक्राथे कोटयाञ्चकृढ्वे कोटयाञ्चक्रे कोटयाञ्चकृवहे कोटयाञ्चकृमहे भुवः अनुप्रयोगे कोटयां बभूव कोटयां बभूवतुः कोटयां बभूवुः कोटयां बभूविथ कोटयां बभूवथुः कोटयां बभूव कोटयां बभूव कोटयां बभूविव कोटयां बभूविम असः अनुप्रयोगे कोटयामास कोटयामासतुः कोटयामासुः कोटयामासिथ कोटयामासथुः कोटयामास कोटयामास कोटयामासिव कोटयामासिम लुटि कोटयिता कोटयितारौ कोटयितारः कोटयितासे कोटयितासाथे कोटयिताध्वे कोटयिताहे कोटयितास्वहे कोटयितास्महे लृटि कोटयिष्यते कोटयिष्येते कोटयिष्यन्ते कोटयिष्यसे कोटयिष्येथे कोटयिष्यध्वे कोटयिष्ये कोटयिष्यावहे कोटयिष्यामहे लोटि कोटयतां कोटयेतां कोटयन्तां कोटयस्व कोटयेथां कोटयध्वं कोटयै कोटयावहै कोटयामहै लङि अकोटयत अकोटयेताम् अकोटयन्त अकोटयथाः अकोटयेथाम् अकोटयध्वम् अकोटये अकोटयावहि अकोटयामहि ततः विधिलिङि कोटयेत कोटयेयातां कोटयेरन् कोटयेथाः कोटयेयाथां कोटयेध्वं कोटयेय कोटयेवहि कोटयेमहि आशीर्लिङि कोटयिषीष्ट कोटयिषियास्तां कोटयिषीरन् कोटयिषीष्ठाः कोटयिषियास्थां कोटयिषीढ्वं कोटयिषीय कोटयिषीवहि कोटयिषीमहि लुङि अचूकुटत अचूकुटेताम् अचूकुटन्त अचूकुटथाः अचूकुटेथाम् अचूकुटध्वम् अचूकुटे अचूकुटावहि अचूकुटामहि लृङि अकोटयिष्यत अकोटयिष्येताम् अकोटयिष्यन्त अकोटयिष्यथाः अकोटयिष्येथाम् अकोटयिष्यध्वम् अकोटयिष्ये अकोटयिष्यावहि अकोटयिष्यामहि ततः धातुः अस्ति गलश्रवणे श्रवणार्थकः अस्य णिचि उपधावृद्धौ च गालि इति धातुः भवति णन्तः लटि गालयते गालयेते गालयन्ते गालयसे गालयेथे गालयध्वे गालये गालयावहे गालयामहे लिटि गालयाञ्चक्रे गालयाञ्चक्राते गालयाञ्चक्रिरे गालयाञ्चकृषे गालयाञ्चक्राथे गालयाञ्चकृढ्वे गालयाञ्चक्रे गालयाञ्चकृवहे गालयाञ्चकृमहे भुवः अनुप्रयोगे गालयां बभूव गालयां बभूवतुः गालयां बभूवुः गालयां बभूविथ गालयां बभूवथुः गालयां बभूव गालयां बभूव गालयां बभूविव गालयां बभूविम असः अनुप्रयोगे गालयामास गालयामासतुः गालयामासुः गालयामासिथ गालयामासथुः गालयामास गालयामास गालयामासिव गालयामासिम लुटि गालयिता गालयितारौ गालयितारः गालयितासे गालयितासाथे गालयिताध्वे गालयिताहे गालयितास्वहे गालयितास्महे लृटि
गालयिष्यते गालयिष्येते गालयिष्यन्ते गालयिष्यसे गालयिष्येथे गालयिष्यद्भे गालयिष्ये गालयिष्यावहे गालयिष्यामहे लोटी गालयतां गालयेतां गालयन्तां गालयस्व गालयेथां गालयध्वं गालयै गालयावहै गालयामहै लङि अगालयत अगालयेताम् अगालयन्त अगालयथाः अगालयेथाम् अगालयध्वम् अगालये अगालयावहि अगालयामहि विधिलिङि गालयेत गालयेयातां गालयेरन् गालयेथाः गालयेयाथां गालयेध्वं गालयेय गालयेवहि गालयेमहि आशीर्लिङि गालयिषीष्ट गालयिषीयास्तां गालयिषीरन् गालयिषीष्ठाः गालयिषीयास्थां गालयिषीढ्वं गालयिषीय गालयिषीवहि गालयिषीमहि लुङि आशीलिङि सम्पन्नानि अधुना लुङि अजीगलत अजीगलेताम् अजीगलन्त अजीगलथाः अजीगलेथाम् अजीगलध्वम् अजीगले अजीगलावहि अजीगलामहि लृङि अगालयिष्यत अगालयिष्येताम् अगालयिष्यन्त अगालयिष्यथाः अगालयिष्येथाम् अगालयिष्यध्वम् अगालयिष्ये अगालयिष्यावहि अगालयिष्यामहि इति इमानि रूपाणि एतद्धातोः भवन्ति। अग्रे धातुः दृश्यते फल आभण्डने इति। आभण्डनं नाम तत्र तर्कवितर्कादिकम् अथवा वादविवादादिकम् अथवा कस्यचित् विषयस्य निरूपणं यदि कुर्मः तादृशे अर्थे अयं धातुः भवति। णिचि उपधावृद्धौ भालि इति धातुः सिद्धः भवति। अतः लटि भालयते भालयेते भालयन्ते भालयसे भालयेथे भालयध्वे भालये भालयावहे भालयामहे लिटि भालयाञ्चक्रे भालयाञ्चक्राते भालयाञ्चक्रिरे भालयाञ्चकृषे भालयाञ्चक्राथे भालयाञ्चकृढ्वे भालयाञ्चक्रे भालयाञ्चक्रुवहे भालयाञ्चक्रुमहे भुवि लिटि भालयां बभूव भालयां बभूवतुः भालयां बभूवुः भालयां बभूविथ भालयां बभूवथुः भालयां बभूव भालयां बभूव भालयां बभूविव भालयां बभूविम लिटि असि अथवा असि लिटि भालयामास भालयामासतुः भालयामासुः भालयामासिथ भालयामासथुः भालयामास भालयामास भालयामासिव भालयामासिम लुटि भालयिता भालयितारो भालयितारः भालयितासे भालयितासाथे भालयिताध्वे भालयिताहे भालयितास्वहे भालयितास्महे लृटि भालयिष्यते भालयिष्येते भालयिष्यन्ते भालयिष्यसे भालयिष्येथे भालयिष्यध्वे भालयिष्ये भालयिष्यावहे भालयिष्यामहे लोटि भालयतां भालयेतां भालयन्तां भालयस्व भालयेथां भालयध्वं भालयै भालयावहै भालयामहै लङि अभालयत अभालयेताम् अभालयन्त अभालयथाः अभालयेथाम् अभालयध्वम् अभालये अभालयावहि अभालयामहि विधिलिङि भालयेत भालयेयातां भालयेरन् भालयेथाः भालयेयाथां भालयेध्वम् भालयेय भालयेवहि भालयेमहि आशीर्लिङि भालयिषीष्ट भालयिषीयास्तां भालयिषीरन् भालयिषीष्ठाः भालयिषीयास्थां भालयिषीढ्वम् भालयिषीय भालयिषीवहि भालयिषीमहि लुङि अबीभलत अबीभलेताम् अबीभलन्त अबीभलथाः अबीभलेथाम् अबीभलध्वम् अबीभले अबीभलावहि अबीभलामहि आशीर्लिङि अभालयिष्यत अभालयिष्येताम् अभालयिष्यन्त अभालयिष्यथाः अभालयिष्येथाम् अभालयिष्यध्वम् अभालयिष्ये अभालयिष्यावहि अभालयिष्यामहि इति इमानि रूपाणि अस्य धातोः भवन्ति। अग्रे धातुः वर्तते कूट आप्रदाने इति अवसादने इत्येके। अत्र ण्यन्तः कूटि इति धातुः भवति। आप्रदानं नाम अदानं वा अथवा अस्पष्टः कश्चन
व्यवहारविशेषः। अस्तु, लटि कूटयते कूटयेते कूटयन्ते कूटयसे कूटयेथे कूटयध्वे कूटये कूटयावहे कूटयामहे। लृटि कूटयाञ्चक्रे कूटयाञ्चक्राते कूटयाञ्चक्रिरे कूटयाञ्चकृषे कूटयाञ्चक्राथे कूटयाञ्चकृध्वे कूटयाञ्चक्रे कूटयाञ्चक्रुवहे कूटयाञ्चकृमहे। लिटि भुवि कूटयां बभूव कूटयां बभूवतुः कूटयां बभूवुः कूटयां बभूविथ कूटयां बभूवथुः कूटयां बभूव कूटयां बभूव कूटयां बभूविव कूटयां बभूविम। असिलिटि कूटयामास कूटयामासतुः कूटयामासुः कूटयामासिथ कूटयामासथुः कूटयामास कूटयामास कूटयामासिव कूटयामासिम। लुटि कूटयिता कूटयितारौ कूटयितारः कूटयितासि कूटयितास्थः कूटयितास्थः कूटयितास्मि कूटयितास्वः नैव कूटयिता कूटयितारौ कूटयितारः कूटयितासे कूटयितासाथे कूटयिताध्वे कूटयिताहे कूटयितास्वहे कूटयितास्महे। लृटि कूटयिष्यते कूटयिष्येते कूटयिष्यन्ते कूटयिष्यसे कूटयिष्येथे कूटयिष्यध्वे कूटयिष्ये कूटयिष्यावहे कूटयिष्यामहे। लोटि कूटयतां कूटयेतां कूटयन्तां कूटयस्व कूटयेथां कूटयध्वं कूटयै कूटयावहै कूटयामहै। लङि अकूटयत अकूटयेताम् अकूटयन्त अकूटयथाः अकूटयेथाम् अकूटयध्वम् अकूटये अकूटयावहि अकूटयामहि। विधिनिः कूटयेत कूटयेयातां कूटयेरन् कूटयेथाः कूटयेयाथां कूटयेध्वम् कूटयेय कूटयेवहि कूटयेमहि। आशिलिः कूटयिषीष्ट कूटयिषीयास्तां कूटयिषीयास्तां कूटयिषीरन् कूटयिषीष्ठाः कूटयिषीयास्तां कूटयिषीध्वम् कूटयिषीय कूटयिषीवहि कूटयिषीमहि। लुङि अचूकुटत अचूकुटेताम् अचूकुटन्त अचूकुटथाः अचूकुटेथाम् अचूकुटध्वम् अचूकुटे अचूकुटावहि अचूकुटामहि। लृङि अकूटयिष्यत अकूटयिष्येताम् अकूटयिष्यन्त अकूटयिष्यथाः अकूटयिष्येथाम् अकूटयिष्यध्वम् अकूटयिष्ये अकूटयिष्यावहि अकूटयिष्यामहि इति इमानि अस्य धातोः रूपाणि भवन्ति। कुट्टप्रतापने इति भवति अग्रिमः धातुः। अस्य ण्यन्तः अयं धातुः भवति कुट्टि इति। कुट्टयते कुट्टयेते कुट्टयन्ते कुट्टयसे कुट्टयेथे कुट्टयध्वे कुट्टये कुट्टयावहे कुट्टयामहे। लिटि कुट्टयाञ्चक्रे कुट्टयाञ्चक्राते कुट्टयाञ्चक्रिरे कुट्टयाञ्चकृषे कुट्टयाञ्चक्राथे कुट्टयाञ्चकृध्वे कुट्टयाञ्चक्रे कुट्टयाञ्चकृवहे कुट्टयाञ्चकृमहे। ततः लिटि भुवि कुट्टयां बभूव कुट्टयां बभूवतुः कुट्टयां बभूवुः कुट्टयां बभूविथ कुट्टयां बभूवथुः कुट्टयां बभूव कुट्टयां बभूव कुट्टयां बभूविव कुट्टयां बभूविम। लिटि असि कुट्टयामास कुट्टयामासतुः कुट्टयामासुः कुट्टयामासिथ कुट्टयामासथुः कुट्टयामास कुट्टयामास कुट्टयामासिव कुट्टयामासिम। लुटि कुट्टयिता कुट्टयितारौ कुट्टयितारः कुट्टयितास्ये कुट्टयितासाथे कुट्टयिताध्वे कुट्टयिताहे कुट्टयितास्वहे कुट्टयितास्महे। लृटि कुट्टयिष्यते कुट्टयिष्येते कुट्टयिष्यन्ते कुट्टयिष्यसे कुट्टयिष्येथे कुट्टयिष्यध्वे कुट्टयिष्ये कुट्टयिष्यावहे कुट्टयिष्यामहे। लोटि कुट्टयतां कुट्टयेतां कुट्टयन्तां कुट्टयस्व कुट्टयेथां कुट्टयध्वं कुट्टयै कुट्टयावहै कुट्टयामहै। लङि अकुट्टयत अकुट्टयेताम् अकुट्टयन्त अकुट्टयथाः अकुट्टयेथाम् अकुट्टयध्वम् अकुट्टये अकुट्टयावहि अकुट्टयामहि। विधिनिः कुट्टयेत कुट्टयेयातां कुट्टयेरन् कुट्टयेथाः कुट्टयेयाथां कुट्टयेध्वम् कुट्टयेय कुट्टयेवहि कुट्टयेमहि। आशिलिः कुट्टयिषीष्ट कुट्टयिषीयास्तां कुट्टयिषीरन् कुट्टयिषीष्ठाः कुट्टयिषीयास्थां कुट्टयिषीध्वम् कुट्टयिषीय कुट्टयिषीवहि कुट्टयिषीमहि। लुङि अचुकुट्टत अचुकुट्टेताम् अचुकुट्टन्त अचुकुट्टथाः अचुकुट्टेथाम् अचुकुट्टध्वम् अचुकुट्टे अचुकुट्टावहि अचुकुट्टामहि। लृङि
अकुट्टयिष्यत अकुट्टयिष्येताम् अकुट्टयिष्यन्त अकुट्टयिष्यथाः अकुट्टयिष्येथाम् अकुट्टयिष्यध्वम् अकुट्टयिष्ये अकुट्टयिष्यावहि अकुट्टयिष्यामहि इति एतद्धातोः रूपाणि भवन्ति। अग्रे धातुः दृश्यते वञ्चु प्रलम्भने इति। अस्य ण्यन्तत्वे धातुः भवति वञ्चि इति, नाम ण्यन्तः धातुः वञ्चि। अस्य लटि वञ्चयते वञ्चयेते वञ्चयन्ते वञ्चयसे वञ्चयेथे वञ्चयध्वे वञ्चये वञ्चयावहे वञ्चयामहे लिटि वञ्चयाञ्चक्रे वञ्चयाञ्चक्राते वञ्चयाञ्चक्रिरे वञ्चयाञ्चक्रुषे वञ्चयाञ्चक्राथे वञ्चयाञ्चक्रिड्वे वञ्चयाञ्चक्रे वञ्चयाञ्चक्रुवहे वञ्चयाञ्चक्रुमहे लिटि भुवि वञ्चयां बभूव वञ्चयां बभूवतुः वञ्चयां बभूवुः वञ्चयां बभूविथ वञ्चयां बभूवथुः वञ्चयां बभूव वञ्चयां बभूव वञ्चयां बभूविव वञ्चयां बभूविम लिटि असि वञ्चयामास वञ्चयामासतुः वञ्चयामासुः वञ्चयामासिथ वञ्चयामासथुः वञ्चयामास वञ्चयामास वञ्चयामासिव वञ्चयामासिम लुटि वञ्चयिता वञ्चयितारौ वञ्चयितारः वञ्चयितासे वञ्चयितासाथे वञ्चयिताध्वे वञ्चयिताहे वञ्चयितास्वहे वञ्चयितास्महे लृटि वञ्चयिष्यते वञ्चयिष्येते वञ्चयिष्यन्ते वञ्चयिष्यसे वञ्चयिष्येथे वञ्चयिष्यध्वे वञ्चयिष्ये वञ्चयिष्यावहे वञ्चयिष्यामहे लोटि वञ्चयतां वञ्चयेतां वञ्चयन्तां वञ्चयस्व वञ्चयेथां वञ्चयध्वं वञ्चयै वञ्चयावहै वञ्चयामहे लङि अवञ्चयत अवञ्चयेताम् अवञ्चयन्त अवञ्चयथाः अवञ्चयेथाम् अवञ्चयध्वम् अवञ्चये अवञ्चयावहि अवञ्चयामहि विधिलिङि वञ्चयेत वञ्चयेयातां वञ्चयेरन् वञ्चयेथाः वञ्चयेयाथां वञ्चयेध्वम् वञ्चयेय वञ्चयेवहि वञ्चयेमहि आशीर्लिङि वञ्चयीषीष्ट वञ्चयीषीयास्तां वञ्चयीषीरन् वञ्चयीषीष्ठाः वञ्चयीषीयास्थां वञ्चयीषीढ्वम् वञ्चयीषीय वञ्चयीषीवहि वञ्चयीषीमहि ततः लुङि अववञ्चत अववञ्चेताम् अववञ्चन्त अववञ्चथाः अववञ्चेथाम् अववञ्चध्वम् अववञ्चे अववञ्चावहि अववञ्चामहि लृङि अवञ्चयिष्यत अवञ्चयिष्येताम् अवञ्चयिष्यन्त अवञ्चयिष्यथाः अवञ्चयिष्येथाम् अवञ्चयिष्यध्वम् अवञ्चयिष्ये अवञ्चयिष्यावहि अवञ्चयिष्यामहि इति अस्य धातोः रूपाणि भवन्ति। अग्रे धातुः वर्तते वृषशक्तिबन्धने इति। अग्रे कथयति शक्तिबन्धनं प्रजननसामर्थ्यं शक्तिबन्धश्च इति अर्थस्पष्टता क्रियते। वर्षयते इति एकं क्रियापदं प्रदत्तं वर्तते। इदानीम् अस्य रूपाणि वदामः। अत्र ण्यन्तः धातुः तत्र पुगन्तलघुपदे सति ऋ इति वर्णस्य रपरस्सन् गुणः भवति वर्षि इति धातुः जायते। अतः अस्य लटिपरस्मैपदपक्षे नैव आत्मनेपदपक्षे एव भवन्ति रूपाणि क्षन्तव्यः। वर्षयते वर्षयेते वर्षयन्ते वर्षयसे वर्षयेथे वर्षयध्वे वर्षये वर्षयावहे वर्षयामहे लिटि वर्षयाञ्चक्रे वर्षयाञ्चक्राते वर्षयाञ्चक्रिरे वर्षयाञ्चकृषे वर्षयाञ्चक्राथे वर्षयाञ्चक्रिड्वे वर्षयाञ्चक्रे वर्षयाञ्चक्रुवहे वर्षयाञ्चक्रुमहे भुवः अनुप्रयोगे वर्षयां बभूव वर्षयां बभूवतुः वर्षयां बभूवुः वर्षयां बभूविथ वर्षयां बभूवथुः वर्षयां बभूव वर्षयां बभूव वर्षयां बभूविव वर्षयां बभूविम असः अनुप्रयोगे वर्षयामास वर्षयामासतुः वर्षयामासुः वर्षयामासिथ वर्षयामासथुः वर्षयामास वर्षयामास वर्षयामासिव वर्षयामासिम ततः लुटि वर्षयिता वर्षयितारौ वर्षयितारः वर्षयितासे वर्षयितासाथे वर्षयिताध्वे वर्षयिताहे वर्षयितास्वहे वर्षयितास्महे लृटि
वर्षयिष्यते वर्षयिष्येते वर्षयिष्यन्ते वर्षयिष्यसे वर्षयिष्येथे वर्षयिष्यद्ध्ये वर्षयिष्ये वर्षयिष्यावहे वर्षयिष्यामहे। ततः लोटि वर्षयतु वर्षयतात् वर्षयतां वर्षयन्तु वर्षय वर्षयतात् वर्षयतं वर्षयत वर्षयाणि वर्षयाव वर्षयाम। लुटि वर्षयतां वर्षयेतां वर्षयन्तां वर्षयस्व वर्षयेथां वर्षयध्वं वर्षयै वर्षयावहै वर्षयामहै। लङि अवर्षयत अवर्षयेताम् अवर्षयन्तः अवर्षयथाः अवर्षयेथाम् अवर्षयध्वम् अवर्षये अवर्षयावहि अवर्षयामहि। विधिलिङि वर्षयेत वर्षयेयातां वर्षयेरन् वर्षयेथाः वर्षयेयाथां वर्षयेध्वम् वर्षयेय वर्षयेवहि वर्षयेमहि। लृङि वर्षयिषीष्ट वर्षयिषीयास्तां वर्षयिषीरन् वर्षयिषीष्ठाः वर्षयिषीयास्थां वर्षयिषीढ्वं वर्षयिषीय वर्षयिषीवहि वर्षयिषीमहि। ततः लङि अववर्षत अववर्षेताम् अववर्षन्त अववर्षथाः अववर्षेथाम् अववर्षध्वम् अववर्षे अववर्षावहि अववर्षामहि। लृङि अवर्षयिष्यत अवर्षयिष्येताम् अवर्षयिष्यन्त अवर्षयिष्यथाः अवर्षयिष्येथाम् अवर्षयिष्यध्वम् अवर्षयिष्ये अवर्षयिष्यावहि अवर्षयिष्यामहि। इति वृष इति धातोः रूपाणि भवन्ति। अग्रे धातुः वर्तते मद तृप्तियोगे। मादयते इति एकं रूपं मूले दृश्यते। वदामः लटि मादयते मादयेते मादयन्ते मादयसे मादयेथे मादयध्वे मादये मादयावहे मादयामहे। लिटि मादयाञ्चक्रे मादयाञ्चक्राते मादयाञ्चक्रिरे मादयाञ्चकृषे मादयाञ्चक्राथे मादयाञ्चक्रिढ्वे मादयाञ्चक्रे मादयाञ्चक्रिवहे मादयाञ्चक्रिमहे। लिटि भुवि मादयां बभूव मादयां बभूवतुः मादयां बभूवुः मादयां बभूविथ मादयां बभूवथुः मादयां बभूव मादयां बभूव मादयां बभूविव मादयां बभूविम। लिटि असि मादयामास मादयामासतुः मादयामासुः मादयामासिथ मादयामासतुः मादयामास मादयामास मादयामासिव मादयामासिम। मादयिता मादयितारौ मादयितारः मादयितासे मादयितासाथे मादयिताध्वे मादयिताहे मादयितास्वहे मादयितास्महे। लृटि मादयिष्यते मादयिष्येते मादयिष्यन्ते मादयिष्यसे मादयिष्येथे मादयिष्यध्वे मादयिष्ये मादयिष्यावहे मादयिष्यामहे। लोटि मादयतां मादयेतां मादयन्तां मादयस्व मादयेथां मादयध्वं मादयै मादयावहै मादयामहै। लङि अमादयत अमादयेताम् अमादयन्त अमादयथाः अमादयेथाम् अमादयध्वम् अमादये अमादयावहि अमादयामहि। विधिलिङि मादयेत मादयेयातां मादयेरन् मादयेथाः मादयेयाथां मादयेध्वम् मादयेध्वं मादयेय मादयेवहि मादयेमहि। आशीलिङि मादयिषीष्ट मादयिषीयास्तां मादयिषीरन् मादयिषीष्ठाः मादयिषीयास्थां मादयिषीढ्वं मादयिषीय मादयिषीवहि मादयिषीमहि। लुङि अमीमदत अमीमदताम् अमीमदेताम् अमीमदन्त अमीमदथाः अमीमदेथाम् अमीमदध्वम् अमीमदे अमीमदावहि अमीमदामहि। लृटि अमादयिष्यत अमादयिष्येताम् क्षन्तव्य लृङि अमादयिष्यत अमादयिष्येताम् अमादयिष्यन्त अमादयिष्यथाः अमादयिष्येथाम् अमादयिष्यध्वम् अमादयिष्ये अमादयिष्यावहि अमादयिष्यामहि। इति इमानि रूपाणि अस्य धातोः भवन्ति। अग्रे धातुः वर्तते दिवु परिकूजने इति। परिकूजनार्थे अयं धातुः भवति। परिकूजनं नाम शोकविशेषः। उदित् अयं धातुः भवति। अस्य ण्यन्तः लघुपदगुणे सति ण्यन्तः धातुः देवि इति सम्पद्यते। लटि देवयते देवयेते देवयन्ते देवयसे देवयेथे देवयध्वे देवये देवयावहे देवयामहे। लिटि देवयाञ्चक्रे देवयाञ्चक्राते देवयाञ्चक्रिरे
चक्राथे देवयान चकृषे देवयान चक्राथे देवयान चकृष्ठे देवयान चक्रे देवयान चकृमहे देवयान चकृमहे। ततः लिटि भुवि देवयां बभूव देवयां बभूवतुः देवयां बभूवुः देवयां बभूविथ देवयां बभूवथुः देवयां बभूव देवयां बभूव देवयां बभूविव देवयां बभूविम। असः अनुप्रयोगे देवयामास देवयामासतुः देवयामासुः देवयामासिथ देवयामासथुः देवयामास देवयामास देवयामासिव देवयामासिम। लुटि देवयिता देवयितारो देवयितारः देवयितासे देवयितासाथे देवयिताध्वे देवयिताहे देवयितास्वहे देवयितास्महे। लृटि देवयिष्यते देवयिष्येते देवयिष्यन्ते देवयिष्यसे देवयिष्येथे देवयिष्यध्वे देवयिष्ये देवयिष्यावहे देवयिष्यामहे। ततः लोटि देवयतां देवयेतां देवयन्तां देवयस्व देवयेथां देवयध्वं देवयै देवयावहै देवयामहै। लङि अदेवयत अदेवयेताम् अदेवयन्त अदेवयथाः अदेवयेथाम् अदेवयध्वम् अदेवये अदेवयावहि अदेवयामहि। विधिलिङि देवयेत देवयेयातां देवयेरन् देवयेथाः देवयेयाथां देवयेध्वं देवयेय देवयेवहि देवयेमहि। ततः आशीर्लिङ्गि भवति देवयीशीष्ट देवयीषीयास्तां देवयीषीरन् देवयीशीष्ठाः देवयीषीयास्तां देवयीषीढ्वं देवयीषीय देवयीषीवहि देवयीषीमहि। लुङि अदीदिवत अदीदिवेताम् अदीदिवन्त अदीदिवथाः अदीदिवेथाम् अदीदिवध्वम् अदीदिवे अदीदिवावहि अदीदिवामहि। लृङि अदेवयिष्यत अदेवयिष्येताम् अदेवयिष्यन्त अदेवयिष्यथाः अदेवयिष्येथाम् अदेवयिष्यध्वम् अदेवयिष्ये अदेवयिष्यावहि अदेवयिष्यामहि। ततः अग्रे भवति धातुः गृ विज्ञाने तस्य गारयते इति एकं रूपं प्रदत्तं वर्तते। नाम णिचि परतः अजन्तस्य अङ्गस्य वृद्धिः अचोन्यणितित्यनेन भवति। अतः गारीति रूपं गारीति ण्यन्तः धातुः लभ्यते। अस्य लटि गारयते गारयेते गारयन्ते गारयसे गारयेथे गारयध्वे गारये गारयावहे गारयामहे। लिटि गारयान् चक्रे गारयान् चक्राते गारयान् चक्रिरे गारयान् चकृषे गारयान् चक्राथे गारयान् चकृढ्वे गारयान् चक्रे गारयान् चकृवहे गारयान् चकृमहे। लिटि भुवि गारयां बभूव गारयां बभूवतुः गारयां बभूवुः गारयां बभूविथ गारयां बभूवत्थुः गारयां बभूव गारयां बभूव गारयां बभूविव गारयां बभूविम। लिटि असि गारयामास गारयामासतुः गारयामासुः गारयामासिथ गारयामासतुः गारयामास गारयामास गारयामासिव गारयामासिम। लुटि गारयिता गारयितारौ गारयितारः गारयितासे गारयितासाथे गारयिताध्वे गारयिताहे गारयितास्वहे गारयितास्महे। लोटि गारयतां गारयेतां गारयन्तां गारयस्व गारयेथां गारयध्वं गारयै गारयावहै गारयामहै। लङि अगारयत अगारयेताम् अगारयन्त अगारयथाः अगारयेथाम् अगारयध्वम् अगारये अगारयावहि अगारयामहि। विधिलिङि गारयेत गारयेयातां गारयेरन् गारयेथाः गारयेयाथां गारयेध्वं गारयेय गारयेवहि गारयेमहि। आशीर्लिङि गारयीशीष्ट गारयीषीयास्तां गारयीषीरन् गारयीशीष्ठाः गारयीषीयास्तां गारयीषीढ्वं गारयीषीय गारयीषीवहि गारयीषीमहि। लङि लुङि अजीगरत अजीगरेताम् अजीगरन्त अजीगरथाः अजीगरेथाम् अजीगरध्वम् अजीगरे अजीगरावहि अजीगरामहि। लृङि अगारयिष्यत अगारयिष्येताम् अगारयिष्यन्त अगारयिष्यथाः अगारयिष्येथाम् अगारयिष्यध्वम् अगारयिष्ये अगारयिष्यावहि अगारयिष्यामहि। अग्रे धातुः भवति विदचेतनाख्याननिवासनेषु चेतना अर्थे भवति आख्यानार्थे भवति निवासार्थे च भवति। अस्य
एकं रूपं प्रदत्तं वर्तते वेदयते। अन्येषु लकारेषु अथवा सर्वस्मिन् अपि लकारे वयं रूपाणि वदामः। अत्र णिचि सति लघुपदगुणः भवति। वेदि इति धातुः जायते। अस्य लटि परस्मैपदपक्षे वेदयते वेदयेते वेदयन्ते वेदयसे वेदयेथे वेदयध्वे वेदये वेदयावहे वेदयामहे। लिटि वेदयाञ्चक्रे वेदयाञ्चक्राते वेदयाञ्चक्रिरे चकृषे वेदयाञ्चक्राथे वेदयाञ्चकृड्वे वेदयाञ्चक्रे वेदयाञ्चकृवहे वेदयाञ्चकृमहे। लिटि भुवि वेदयां बभूव वेदयां बभूवतुः वेदयां बभूवुः वेदयां बभूविथ वेदयां बभूवथुः वेदयां बभूव वेदयां बभूव वेदयां बभूविव वेदयां बभूविम। लिटि असि वेदयामास वेदयामासतुः वेदयामासुः वेदयामासिथ वेदयामासतुः वेदयामास वेदयामास वेदयामासिव वेदयामासिम। लुटि वेदयिता वेदयितारो वेदयितारः वेदयितासे वेदयितासाथे वेदयिताध्वे वेदयिताहे वेदयितास्वहे वेदयितास्महे। लृटि वेदयिष्यते वेदयिष्येते वेदयिष्यन्ते वेदयिष्यसे वेदयिष्येथे वेदयिष्यध्वे वेदयिष्ये वेदयिष्यावहे वेदयिष्यामहे। लोटि वेदयतां वेदयेतां वेदयन्तां वेदयस्व वेदयेथां वेदयध्वं वेदयै वेदयावहै वेदयामहि। लङि अवेदयत अवेदयेताम् अवेदयन्त अवेदयथाः अवेदयेथाम् अवेदयध्वम् अवेदये अवेदयावहि अवेदयामहि। विधिनि वेदयेत वेदयेयातां वेदयेरन् वेदयेथाः वेदयेयाथां वेदयेध्वम् वेदयेय वेदयेवहि वेदयेमहि। आशिलिङि वेदयीशिष्ट वेदयीषीयास्तां वेदयीषीरन् वेदयीषीष्ठाः वेदयीषीयास्थां वेदयीषीध्वं वेदयीषीय वेदयीषीवहि वेदयीषीमहि। लुङि अवीविदत अवीविदेताम् अवीविदन्त अवीविदथाः अवीविदेथाम् अवीविदध्वम् अवीविदे अवीविदावहि अवीविदामहि। लृङि अवेदयिष्यत अवेदयिष्येताम् अवेदयिष्यन्त अवेदयिष्यथाः अवेदयिष्येथाम् अवेदयिष्यथाः अवेदयिष्येथाम् अवेदयिष्यध्वम् अवेदयिष्ये अवेदयिष्यावहि अवेदयिष्यामहि इति विदधातोः रूपाणि भवन्ति। अग्रे व्याख्याता कथयति विदधातोः अर्थभेदे विकरणभेदं सङ्गृह्णाति सत्तायां विद्यते इत्यादि श्लोकेन। नाम अस्मिन् श्लोके तत्र सर्वस्मिन्नपि धातुपाठे यत्र यत्र विदधातुः पठितः वर्तते तत्र अर्थभेदे सति नाम विकरणभेदे सति अर्थभेदोऽपि भवति इति एकेन श्लोकेन अत्र पाठयितॄणां सरलतायै सङ्ग्रहणं कृतवान् अस्ति ग्रन्थकारः। श्लोकः एवं भवति सत्तायां विद्यते ज्ञाने वेत्ति विन्ते विचारणे विन्दते विन्दति प्राप्तौ शन् लुक् श्नं शेष्विदं क्रमात् इत्युच्यते। अत्र श्लोकस्य अर्थः कथं ज्ञातव्यः नाम पश्यन्तु। सत्तार्थे विद्यते इति भवति। अन्ते अन्तिमं पादं प्रति गच्छन्तु। श्यन् लुक् श्नं शेषु इदं क्रमात् ज्ञातव्यं। नाम सत्तायां विद्यते इति भवति कदा यदा अयं धातुः षण्विकरणः भवति। षण्विकरणः कः? दिवादिगणः। एवं खलु? अग्रे कथ्यते ज्ञाने वेत्ति विन्ते ज्ञाने वेत्ति नाम ज्ञानार्थे वेत्ति इति रूपं भवति कदा? यदा अयं धातुः लुग्विकरणः भवति। लुग्विकरणो नाम अदादिगणः। विन्ते विचारणे विन्ते इति भवति कदा? विचारणार्थे यदा अयं श्नं विकरणः भवति। श्नम् अर्थात् रुदादिभ्यः श्नं यदा अयं रुदादिगणीयः भवति विदधातुः। विन्दते विन्दति प्राप्तौ नाम विन्दते विन्दति इति प्राप्त्यर्थे भवति कदा? यदा अयं धातुः शविकरणः भवति। शविकरणः कः? तौदादिकः। एवं खलु? शेषु इदं क्रमात्।
इति एवं रीत्या अत्र विदधातोः सन्दर्भे अयं श्लोकः एकः यदि स्मर्यते तर्हि पर्याप्तं भवति। सर्वेपि अर्थाः अस्माकं स्पष्टाः भवन्ति, गणाः अपि तत्समये एव स्मृताः भवन्ति इति भावः। अग्रे धातुः वर्तते मानस्तम्बे, स्तम्भे इत्यर्थे। स्तम्भ इति न स्तम्भः इति महाप्राणः वर्तते। तत्र स्तम्भं नाम, स्तम्भः नाम अत्र तदेव गर्वः, स्थैर्यं वा एतादृश अर्थः अत्र भवति। ण्यन्ते अयं धातुः मानि इति जायते, अतः अस्य लटिपरस्मैपदपक्षे क्षन्तव्यः, आत्मनेपदे एव भवन्ति। मानयते, मानयेते, मानयन्ते, मानयसे, मानयेथे, मानयध्वे, मानये, मानयावहे, मानयामहे। लिटि मानयाञ्चक्रे, मानयाञ्चक्राते, मानयाञ्चक्रिरे, मानयाञ्चक्रुषे, मानयाञ्चक्राथे, मानयाञ्चक्रुड्वे, मानयाञ्चक्रे, मानयाञ्चक्रुवहे, मानयाञ्चक्रिमहे। लिटि भुवि मानयां बभूव, मानयां बभूवतुः, मानयां बभूवुः, मानयां बभूविथ, मानयां बभूवथुः, मानयां बभूव, मानयां बभूव, मानयां बभूविव, मानयां बभूविम। लिटि असि मानयामास, मानयामासतुः, मानयामासुः, मानयामासिथ, मानयामासतुः, मानयामास, मानयामास, मानयामासिव, मानयामासिम। लुटि मानयिता, मानयितारौ, मानयितारः, मानयितासे, मानयितासाथे, मानयिताध्वे, मानयिताहे, मानयितास्वहे, मानयितास्महे। लृटि मानयिष्यते, मानयिष्येते, मानयिष्यन्ते, मानयिष्यसे, मानयिष्येथे, मानयिष्यध्वे, मानयिष्ये, मानयिष्यावहे, मानयिष्यामहे। लोटि मानयतां, मानयेतां, मानयन्तां, मानयस्व, मानयेथां, मानयध्वं, मानयै, मानयावहै, मानयामहि। तदनन्तरं लङ्लकारः भवति। अमानयत, अमानयेताम्, अमानयन्ताम्, अमानयस्व, अमानयेथाम्, अमानयध्वम्, अमानये, अमानयावहि, अमानयामहि। विधिलिङ्गि मानयेत, मानयेयातां, मानयेरन्, मानयेथाः, मानयेयाथां, मानयेध्वं, मानयेय, मानयेवहि, मानयेमहि। लृङि मानयिषीष्ट, मानयिषीयास्तां, मानयिषीरन्, मानयिषीष्ठाः, मानयिषीयास्थां, मानयिषीढ्वं, मानयिषीय, मानयिषीवहि, मानयिषीमहि। लुङि अमीमनत, अमीमनेताम्, अमीमनन्त, अमीमनथाः, अमीमनेथाम्, अमीमनध्वम्, अमीमने, अमीमनावहि, अमीमनामहि। लृङि अमानयिष्यत, अमानयिष्येताम्, अमानयिष्यन्त, अमानयिष्यथाः, अमानयिष्येथाम्, अमानयिष्यध्वम्, अमानयिष्ये, अमानयिष्यावहि, अमानयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते यु जुगुप्सायां, जुगुप्सार्थकः एषः धातुः भवति। अत्र णिचि णिचि अचुण्यणितितनेन वृद्धिः भवति, यौ इ इति जायते। तदनन्तरम् आवादेशे सति प्रकृते यावि इति धातुः सम्पन्नः भवति। अस्य लटि यावयते, यावयेते, यावयन्ते, यावयसे, यावयेथे, यावयध्वे, यावये, यावयावहे, यावयामहे इति इमानि रूपाणि भवन्ति। लिटि यावयाञ्चक्रे, यावयाञ्चक्राते, यावयाञ्चक्रिरे, यावयाञ्चक्राथे, यावयाञ्चक्रिषे, यावयाञ्चक्राथे, यावयाञ्चक्रिड्वे, यावयाञ्चक्रे, यावयाञ्चक्रिवहे, यावयाञ्चक्रिमहे। भुवः अनुप्रयोगे यावयां बभूव, यावयां बभूवतुः, यावयां बभूवुः, यावयां बभूविथ, यावयां बभूवथुः, यावयां बभूव, यावयां बभूव, यावयां बभूविव, यावयां बभूविम। लिटि असि यावयामास, यावयामासतुः, यावयामास, यावयामासतुः, यावयामासुः, यावयामासिथ, यावयामासथुः, यावयामास, यावयामास, यावयामासिव, यावयामासिम। लुटि यावयिता, यावयितारौ, यावयितारः, यावयितासे, यावयितासाथे, यावयिताध्वे, यावयिताहे, यावयितास्वहे, यावयितास्महे। तदनन्तरं
लुटि भवति यावयिता यावयितारौ यावयितारः यावयितासे यावयितासाथे यावयिताध्वे यावयिताहे यावयितास्वहे यावयितास्महे। लृटि यावयिष्यते यावयिष्येते यावयिष्यन्ते यावयिष्यसे यावयिष्येथे यावयिष्यध्वे यावयिष्ये यावयिष्यावहे यावयिष्यामहे। लोटि यावयतां यावयेतां यावयन्तां यावयस्व यावयेथां यावयध्वं यावयै यावयावहै यावयामहै। लङि लङि यावयतां यावयेतां यावयन्तां यावयस्व यावयेथां यावयध्वं यावयै यावयावहै यावयामहै। विधिलिङि यावयेत यावयेयातां। विधिलिङि पुनः वदामि यावयेत यावयेयातां यावयेरन् यावयेथाः यावयेयाथां यावयेध्वं यावयेय यावयेवहि यावयेमहि। आशीर्लिङि यावयीशीष्ट यावयीषीयास्तां यावयीषीरन् यावयीशीष्ठाः यावयीषीयास्थां यावयीषीढ्वं यावयीषीय यावयीषीवहि यावयीषीमहि। लुङि अयीयवत अयीयवेताम् अयीयवन्त अयीयवथाः अयीयवेथाम् अयीयवध्वम् अयीयवे अयीयवावहि अयीयवामहि। लृङि अयावयिष्यत अयावयिष्येताम् अयावयिष्यन्त अयावयिष्यथाः अयावयिष्येथाम् अयावयिष्यध्वम् अयावयिष्ये अयावयिष्यावहि अयावयिष्यामहि। ततः अग्रे धातुः अस्ति कुस्मनाम्नो वा इति गणसूत्रमपि अस्ति, धातुः अपि अस्ति। व्याख्याता कथयति गणसूत्रम् अग्रे कथयति कुस्मेति पृथक् पदम् अविभक्तिकं तदा कुस्म इति धातुरिति। कुस्म इति धातुः कुत्सितस्मयने वर्तते। कुत्सितस्मयनं तत्र नाम अयोग्यरीत्या हसनं तादृशं कुत्सितस्मयनम् इत्युच्यते। एवं खलु व्याख्याता कथयति कुत्सितस्मयने वर्तते इति शेषपूर्णं व्याख्यानादिति इति भावः। कथयति कुस्मयते इति आकुस्मीयत्वाद् अकृतृगेऽपि फले आत्मनेपदम् आकुस्माद् आत्मनेपदिनः इत्यत्र आङ् अभिविधौ इत्याश्रयणादिति भावः। अस्तु, तत्र अग्रे लटः रूपमेकं मूले दृश्यते कुस्मयते, ततः लुङः रूपं प्रदत्तं वर्तते। लुङि व्याख्याता अपि कथयन्नस्ति, तत्र किं कथयिष्यति इति द्रक्ष्यामः। आदौ लुङः पूर्वं रूपाणि यानि भवन्ति तानि वदामः। अस्तु, तर्हि लटि कुस्मयते कुस्मयेते कुस्मयन्ते कुस्मयसे कुस्मयेथे कुस्मयध्वे कुस्मये कुस्मयावहे कुस्मयामहे। लिटि कुस्मयाञ्चक्रे कुस्मयाञ्चक्राते कुस्मयाञ्चक्रिरे कुस्मयाञ्चकृषे कुस्मयाञ्चक्राथे कुस्मयाञ्चकृड्ध्वे कुस्मयाञ्चक्रे कुस्मयाञ्चकृवहे कुस्मयाञ्चकृमहे। लिटि भुवि कुस्मयां बभूव कुस्मयां बभूवतुः कुस्मयां बभूवुः कुस्मयां बभूविथ कुस्मयां बभूवथुः कुस्मयां बभूव कुस्मयां बभूव कुस्मयां बभूविव कुस्मयां बभूविम। लिटि असि कुस्मयामास कुस्मयामासतुः कुस्मयामासुः कुस्मयामासिथ कुस्मयामासथुः कुस्मयामास कुस्मयामास कुस्मयामासिव कुस्मयामासिम। लुटि कुस्मयिता कुस्मयितारो कुस्मयितारः कुस्मयितासे कुस्मयिताध्वे कुस्मयिताहे नैव कुस्मयिता कुस्मयितारौ कुस्मयितारः कुस्मयिताहे कुस्मयितास्वहे कुस्मयितास्महे कुस्मयिताहे कुस्मयितास्वहे कुस्मयितास्महे। लृटि कुस्मयिष्यते कुस्मयिष्येते कुस्मयिष्यन्ते कुस्मयिष्यसे कुस्मयिष्येथे कुस्मयिष्यध्वे कुस्मयिष्ये कुस्मयिष्यावहे कुस्मयिष्यामहे। लोटि कुस्मयतां कुस्मयेतां कुस्मयन्तां कुस्मयस्व कुस्मयेथां कुस्मयध्वं कुस्मयै कुस्मयावहै कुस्मयामहै। लुङि अकुस्मयत अकुस्मयेताम् अकुस्मयन्त अकुस्मयथाः अकुस्मयेथाम् अकुस्मयध्वम् अकुस्मये अकुस्मयावहि अकुस्मयामहि। विधिलिङि
कुस्मयेत कुस्मयेयातां कुस्मयेरन् कुस्मयेथाः कुस्मयेयाथां कुस्मयेध्वं कुस्मयेय कुस्मयेवहि कुस्मयेमहि। आशीलिङ्गि कुस्मयीषीष्ठ कुस्मयीषीयास्तां कुस्मयीषीरन् कुस्मयीषीष्ठाः कुस्मयीषीयास्तां कुस्मयीषीढ्वं कुस्मयीषीय कुस्मयीषीवहि कुस्मयीषीमहि। लुङि अचुकुस्मत अचुकुस्मेताम् अचुकुस्मन्त अचुकुस्मथाः अचुकुस्मेथाम् अचुकुस्मध्वम् अचुकुस्मे अचुकुस्मावहि अचुकुस्मामहि। लृङि अकुस्मयिष्यत अकुस्मयिष्येताम् अकुस्मयिष्यन्त अकुस्मयिष्यथाः अकुस्मयिष्येथाम् अकुस्मयिष्यध्वम् अकुस्मयिष्ये अकुस्मयिष्यावहि अकुस्मयिष्यामहि। एवं लुङि व्याख्यात्रापि किमपि उच्यमानमस्ति खलु, तत् पश्यामः। व्याख्याता कथयति अचुकुस्मत इति उकारस्य गुरुतया अभ्यासस्य लघुपरकत्वाभावान्न सन्वत्वमिति भावः इति कथयति। नाम्नो वेत्यंशं व्याचष्टे इति, अथवा कुस्म इति प्रातिपदिकं ततः धात्वर्थे णिच् इत्याकुस्मीयाः इति मूले किञ्चित् लेखने दोषः जातः अस्ति, तत् परिष्कर्तव्यं। कथयति अथवेति व्याख्याति नाम प्रातिपदिकं तस्माद्वा णिज् भवति इत्यर्थः। तच्च प्रातिपदिकम् इति भवेत्, अत्र अनुस्वारः स्थापने। तच्च प्रातिपदिकं कुस्मशब्दात्मकमेव गृह्यते प्रत्यासक्त्या। तथा च कुस्मेति धातोः कुस्म इति प्रातिपदिकाद्वा णिजिति फलितम्। तत्र धातोः णिचः स्वार्थिकत्वम् अभिप्रेत्य प्रातिपदिकात् णिचि विशेषमाह तत इति मूले, ततः धात्वर्थे णिच्, तस्मात् प्रातिपदिकात् इत्यर्थः, धात्वर्थे इति। करोतीत्यर्थे आचष्टे इत्यर्थे वेत्यर्थः, एतदग्रे पठिष्यते। न च तत्करोतिदाचष्टे इत्येव प्रातिपदिकं णिच्, प्रातिपदिकात् णिच्, एतदपि अग्रे पठिष्यते तत्करोतिदाचष्टे। सिद्ध इति वाच्यं। कुतः आकुस्मात् आत्मनेपदिनः इत्यात्मनेपदनियमार्थत्वात् इत्याकुस्मीयाः, नाम एते आकुस्मीयगणीयाः शब्दाः सिद्धाः भवन्ति। नाम किमपि नास्ति, अत्र कुस्म इति प्रातिपदिकम् आदाय ततः धात्वर्थे णिचि सत्यपि कुस्मयते कुस्मयेते कुस्मयन्ते इत्यादयः प्रयोगाः सिद्ध्यन्ति इत्युक्तं वर्तते। इदानीं तद् धात्वर्थे णिच् विधानं यद् वर्तते, तत्करोतिदाचष्टे इत्यादिकञ्च यद् वर्तते, तत्सर्वं वयम् अग्रे पठिष्यामः इति। आकुस्मीयाः अत्र सम्पन्नाः भवन्ति। इदानीम् अग्रे धातुः द्रष्टव्यः वर्तते। अग्रे धातुः वर्तते चर्चा इति। अयं धातुः अध्ययनार्थे वर्तते। अत्र ण्यन्तः धातुः चर्चि इति सिद्धः भवति। चर्चि इत्यस्य लटिपरस्मैपदपक्षे अत्र इदानीम् उभयपदित्वं पुनः णिचश्च इति उभयपदित्वम् उपस्थितं भविष्यति इति अवधानं कर्तव्यम्। यतोहि आकुस्मीयगणः तु सम्पन्नः प्रवृत्तः। लटिपरस्मैपदपक्षे चर्चयति चर्चयतः चर्चयन्ति चर्चयसि चर्चयथः चर्चयथ चर्चयामि चर्चयावः चर्चयामः। अध्ययनार्थकः अयं धातुः वर्तते इति स्मर्तव्यम्। आत्मनेपदपक्षे चर्चयते चर्चयेते चर्चयन्ते चर्चयसे चर्चयेथे चर्चयद्भे चर्चये चर्चयावहे चर्चयामहे। लिटि परस्मैपदपक्षे चर्चयाञ्चकार चर्चयाञ्चक्रतुः चर्चयाञ्चक्रुः चर्चयाञ्चकर्थ चर्चयाञ्चक्रतुः चर्चयाञ्चक्र चर्चयाञ्चकार चर्चयाञ्चकृव चर्चयाञ्चकृम। भुवः अनुप्रयोगे चर्चयां बभूव चर्चयां बभूवतुः चर्चयां बभूवुः चर्चयां बभूविथ चर्चयां बभूवथुः चर्चयां बभूव चर्चयां बभूव चर्चयां बभूविव चर्चयां बभूविम। असः अनुप्रयोगे चर्चयामास चर्चयामासतुः चर्चयामासुः चर्चयामासिथ चर्चयामासतुः चर्चयामास चर्चयामास चर्चयामासिव चर्चयामासिम। तदनन्तरम् आत्मनेपदपक्षे चर्चयाञ्चक्रे चर्चयाञ्चक्राते चर्चयाञ्चक्रिरे चर्चयाञ्चकृषे चर्चयाञ्चक्राथे चर्चयाञ्चकृढ्वे चर्चयाञ्चक्रे चर्चयाञ्चकृभे चर्चयाञ्चकृमहे। लुटिपरस्मैपदपक्षे चर्चयिता चर्चयितारौ चर्चयितारः चर्चयितासि चर्चयितासि चर्चयितास्थः चर्चयितास्थः चर्चयितास्मि चर्चयितास्वः चर्चयितास्मः। आत्मनेपदपक्षे
चर्चयिता चर्चयितारौ चर्चयितारः चर्चयितासे चर्चयितासाथे चर्चयिताद्वये चर्चयिताहे चर्चयितास्वहे चर्चयितास्महे। लृटि परस्मैपदपक्षे चर्चयिष्यति चर्चयिष्यतः चर्चयिष्यन्ति चर्चयिष्यसि चर्चयिष्यथः चर्चयिष्यथः चर्चयिष्यामि चर्चयिष्यावः चर्चयिष्यामः। आत्मनेपदपक्षे चर्चयिष्यते चर्चयिष्येते चर्चयिष्यन्ते चर्चयिष्यसे चर्चयिष्येथे चर्चयिष्यद्वे चर्चयिष्ये चर्चयिष्यावहे चर्चयिष्यामहे। लोटि परस्मैपदपक्षे चर्चयतु चर्चयतात् चर्चयतां चर्चयन्तु चर्चय चर्चयतात् चर्चयतं चर्चयत चर्चयानि चर्चयाव चर्चयाम। आत्मनेपदपक्षे चर्चयतां चर्चयेतां चर्चयन्तां चर्चयस्व चर्चयेधां चर्चयध्वं चर्चयै चर्चयावहै चर्चयामहि। लङि परस्मैपदपक्षे अचर्चयत् अचर्चयताम् अचर्चयन् अचर्चयः अचर्चयतम् अचर्चयत अचर्चयम् अचर्चयाव अचर्चयाम। आत्मनेपदपक्षे अचर्चयत अचर्चयेताम् अचर्चयन्त अचर्चयथाः अचर्चयेथाम् अचर्चयध्वम् अचर्चये अचर्चयावहि अचर्चयामहि। विधिलिङ्गि परस्मैपदपक्षे चर्चयेत् चर्चयेतां चर्चयेयुः चर्चयेः चर्चयेतं चर्चयेत चर्चयेयं चर्चयेव चर्चयेम। आत्मनेपदपक्षे चर्चयेत चर्चयेयातां चर्चयेरन् चर्चयेथाः चर्चयेयाथां चर्चयेध्वं चर्चयेय चर्चयेवहि चर्चयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे चर्च्यात् चर्च्यास्तां चर्च्यासुः चर्च्याः चर्च्यास्तन् चर्च्यास्त चर्च्यासं चर्च्यास्व चर्च्यास्म। आत्मनेपदपक्षे चर्चयीषीष्ट चर्चयीषीयास्तां चर्चयीषीरन् चर्चयीषीष्ठाः चर्चयीषीयास्तां चर्चयीषीढ्वं चर्चयीषीय चर्चयीषीवहि चर्चयीषीमहि। लुङि परस्मैपदपक्षे अचचर्चत् अचचर्चताम् अचचर्चन् अचचर्चः अचचर्चतम् अचचर्चत अचचर्चम् अचचर्चाव अचचर्चाम। आत्मनेपदपक्षे अचचर्चत अचचर्चेताम् अचचर्चन्त अचचर्चथाः अचचर्चेथाम् अचचर्चध्वम् अचचर्चे अचचर्चावहि अचचर्चामहि। ततः लृङि परस्मैपदपक्षे अचर्चयिष्यत् अचर्चयिष्यताम् अचर्चयिष्यन् अचर्चयिष्यः अचर्चयिष्यतम् अचर्चयिष्यत अचर्चयिष्यम् अचर्चयिष्याव अचर्चयिष्याम। आत्मनेपदपक्षे अचर्चयिष्यत अचर्चयिष्येताम् अचर्चयिष्यन्त अचर्चयिष्यथाः अचर्चयिष्येथाम् अचर्चयिष्यध्वम् अचर्चयिष्ये अचर्चयिष्यावहि अचर्चयिष्यामहि इति इमानि अत्र रूपाणि धातोः भवन्ति। अग्रे धातुः वर्तते बुक्कभषणे इति। भषणार्थकः एषः धातुः भवति। तत्र णिचि सति बुक्कि इति धातुः भवति। अतः अस्य लटि परस्मैपदपक्षे बुक्कयति बुक्कयतः बुक्कयन्ति बुक्कयसि बुक्कयथः बुक्कयथ बुक्कयामि बुक्कयावः बुक्कयामः। आत्मनेपदपक्षे बुक्कयते बुक्कयेते बुक्कयन्ते बुक्कयसे बुक्कयेथे बुक्कयध्वे बुक्कये बुक्कयावहे बुक्कयामहे। लिटि परस्मैपदपक्षे बुक्कयाञ्चकार बुक्कयाञ्चक्रतुः बुक्कयाञ्चक्रुः चकर्थ बुक्कयाञ्चक्रतुः बुक्कयाञ्चक्र बुक्कयाञ्चकार बुक्कयाञ्चकर बुक्कयाञ्चकृव बुक्कयाञ्चकृम। भुवः अनुप्रयोगे बुक्कयां बभूव बुक्कयां बभूवतुः बुक्कयां बभूवुः बुक्कयां बभूविथ बुक्कयां बभूवथुः बुक्कयां बभूव बुक्कयां बभूव बुक्कयां बभूविव बुक्कयां बभूविम। असः अनुप्रयोगे बुक्कयामास बुक्कयामासतुः बुक्कयामासुः बुक्कयामासिथ बुक्कयामासथुः बुक्कयामास बुक्कयामास बुक्कयामासिव बुक्कयामासिम। ततः लुटि बुक्कयिता बुक्कयितारौ बुक्कयितारः बुक्कयितासि बुक्कयितास्थः बुक्कयितास्थ बुक्कयितास्मि बुक्कयितास्वः बुक्कयितास्मः। अनैव लिटि आत्मनेपदपक्षे बुक्कयाञ्चक्रे बुक्कयाञ्चक्राते बुक्कयाञ्चक्रिरे बुक्कयाञ्चकृषे बुक्कयाञ्चक्राथे बुक्कयाञ्चकृढ्वे बुक्कयाञ्चक्रे बुक्कयाञ्चकृवहे बुक्कयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे बुक्कयिता बुक्कयितारौ बुक्कयितारः बुक्कयितासि बुक्कयितास्थः बुक्कयितास्थ बुक्कयितास्मि बुक्कयितास्वः बुक्कयितास्मः। आत्मनेपदपक्षे बुक्कयिता बुक्कयितारौ बुक्कयितारः बुक्कयितासे बुक्कयितासाथे बुक्कयिताद्वे बुक्कयिताहे बुक्कयितास्वहे बुक्कयितास्महे इति लुटि रूपाणि भवन्ति। लृट आरभ्य रूपाणि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते।
श्रौत्रार्हन्ति चणैर्गुणैर्महर्षिभिर्हरिदिवन्दोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे 12 एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।